అందరికీ నమస్కారం అండి నా పేరు అన్నపూర్ణ నేను ఇప్పుడు సుబ్రహ్మణ్య అష్టకం కరాబంబన స్తోత్రం అంటారు ఈ శివ కుటుంబ స్తోత్రాల క్రమంలో చదువుతున్నాను ఇది కనుక మీకు నచ్చినట్టయితే ఒక లైక్ షేరు ఒక సబ్స్క్రైబ్ చేసి నన్ను ఎంకరేజ్ చేయండి థ్యాంక్ యూ हे स्वामिनाथकरुणाकर दीनबन्धो श्रीपार्वतीमुखपङ्कजपद्मबन्धो श्रीसादिदेवगणपूजितपादपद्मा मम देहि करावलम्बम् देवादिदेवनुतदेवगणाधिनादा देवेन्द्रवञ्ज मधुपङ्कजमञ्जुपादा देवऋषि नारदमुनेन्द्रसुगीतकीर्ते वल्लीसनादमम देहि करावलम्बं नित्यान्नदाननिरता किल रोगहरिन् तत्प्राधानपरिपूरितभक्तकाम श्रुत्यागमप्रवणवाचस्य निजस्वरूपा मल्लीसनाद मम क्रौञ्चासुरेन्द्र परिखण्डनशक्तिशूल पासादिशक्तपरिमण्डितदिव्यपाणे श्रीकुण्डलीसधृतदुण्डसिखीन्द्रवाहा मल्लीसनाद मम करावलम्बम् देवादिदेवरथमण्डलमच्छ देवेन्द्रपीठनगरं दृढचापहस्तं सूरं निहच्च सुरकोटीरीष्यमानवल्लीसनादमम देहि करावलम्बम् हारादिरत्नमणियुक्तकिरीटहारकेयूरकिण्डलसुत्कमाभिमाम ीरतारक जयामरवृन्दवञ्जवल्ली सनाद मम देहि करावलम्बं पञ्चाक्षरादिमधुमन्त्रितगाङ्गतोयै पञ्चामृतप्रमुतेन्द्रमुखैर्मन्दै पट्टाभिषिक्तहरियुक्तपरासनाधा वल्ली सनाद मम करावलम्बम् कार्तिकेयकरुणामृतपूर्णदुश्च कामादिरोगकलु कलुषीकृतदुष्टचित्तं भक्त्वा तु मम मकाधराकान्तिकां च वल्लीसनादमम देहि करावलम्बं सुब्रह्मण्यकरामवम्यं पुण्यं ये पठन्ति शिरोत्तमा ते सर्वे मुक्तिमायान्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्यकरावलम्बमिदं प्रातिरुत्थायः पठेत् कोटिजन्मं पाप तत्क्षणादेवनस्यति